सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। बालमोदिनी कथा रत्नात् अपि मूल्यवत्। काचित् महिला प्रतिदिनं पर्वतस्थं मन्दिरं प्रति गत्वा देवं प्रणम्य आगच्छति स्म। एकदा मन्दिरतः आगमनसमये तया कश्चन मणिः प्राप्तः। सः मणिः आकर्षकः आसीत्, उत्कृष्टः च आसीत्। क्षणकालं तं दृष्ट्वा सा स्वमीपे स्थापितवती। किञ्चित् अग्रे यदा गतं तदा कश्चन पान्तः मिलितः। सः नितरां बुभुक्षितः आसीत्। सः तां भोजनम् अयाचत्। सा महिला पातेयम् उद्घाट्य तस्मै पान्ताय भोजनं दत्तवती। भोजनस्वीकारसमये पान्तेन मणिः दृष्टः। सः मणिः अपि याचितः तेन। महिला क्षणं यावत् तं पान्तं नखशिखान्तं दृष्टवती। ततः प्रतिवचनं किमपि अनुक्त्वा तं मणिं तस्मै पान्ताय दत्तवती। पान्तः तं मणिं पर्यशीलयत्। अमूल्यः मणिः एषः इति क्षणमात्रेण एव अवगतं तेन। एतस्य विक्रयणं कृतं चेत् प्रभूतं धनं लभ्येत। ततः मम जीवनं सुखमयं भवेत् इति चिन्तयन् सः अग्रे गतवान्। किञ्चित् कालानन्तरं सः अचिन्तयत्, एषः मणिः अमूल्यः, रत्नम् एव एतत्। तथापि तया महिलया याचनमात्रेण एव एषः मह्यं दत्तः। तया अमूल्यः मणिः अपि तृणाय अमन्यत। तस्याः त्यागशीलता नितरां श्रेष्ठा। ततः मणिं स्वीकुर्वता मया प्रमादः कृतः। अहं तस्याः पुरतः कुब्जः इव अभवम् इति। ततः सः धावन् तस्याः महिलायाः समीपं गत्वा तां प्रणम्य, आर्ये, अमूल्यं रत्नम् एव भवती निर्व्यामोहं मह्यं दत्तवती। लोभेन मया तत् स्वीकृतम् अपि। रत्नात् अपि भवत्याः निर्व्यामोहता त्यागशीलता च श्रेष्ठा। तादृशाः गुणाः मयि अपि यथा भवेयुः तथा आशीर्वादं करोतु भवती। एषः मणिः मास्तु मम इति अवदत्।